ईपीजी पाठशालायां भवतां समेषां स्वागतं व्याहरामि। अहमस्मि राजकुमारमिश्रः। अहं साम्प्रतं राष्ट्रीयसंस्कृतसंस्थानेन सञ्चालिते हरियाणासंस्कृतविद्यापीठे आदर्शमहाविद्यालये सहायकाचार्यपदे कार्यरतोऽस्मि। अहं भवतां समेषां पुरस्तात् काव्यप्रकाशस्य अष्टमं पाठं प्रस्तौमि। इतः पूर्ववर्तिनि पाठे भवन्तः अभिधामूला व्यञ्जनां पठितवन्तः। तत्र अभिधामूला व्यञ्जनायाः वर्णनम् इतोपि अवशिष्टमासीत्। एतदर्थम् एतस्य पाठस्य विधानं भवतां पुरस्तात् कल्पितं वर्तते। अभिधामूला व्यञ्जनायां भवन्तः एकार्थ नियामकाः 14 हेतवः के सन्ति इति ज्ञातवन्तः। केचन शब्दाः नानार्थकाः भवन्ति। तेषां नानार्थकानां शब्दानाम् एकार्थ नियमनं कथं क्रियते तदर्थं मम्मटेन 14 हेतवः कल्पिताः वर्तन्ते। तत्र कुत्रापि कोऽपि हेतुः कार्यं करोति, एकत्रैव सर्वे हेतवः न आपतन्ति, पृथक् पृथक् परिस्थितौ भवति। अतः संयोगात् आरभ्य व्यक्तिपर्यन्तं भवन्तः 14 हेतून् पठितवन्तः। इदानीं तदग्रे यः स्वरहेतुः वर्तते तं स्वरहेतुं भवन्तः पठिष्यन्ति। पुनश्च आदिपदेन व्यञ्जितः यः अभिनयः वर्तते तुमपि भवन्तः पठिष्यन्ति प्रस्तूयमानेन अनेन पाठेन। तदनन्तरम् आर्थिमूलव्यञ्जनोदाहरणं भवन्तः पठिष्यन्ति। पुनश्च व्यञ्जकः शब्दः कथं भवति इति व्यञ्जकशब्दप्रकारमपि भवन्तः ज्ञास्यन्ति प्रस्तूयमानेन अनेन पाठेन। स्वरः स्वरो नाम उदात्तादिः। स्वरः उदात्तादिमहिम्ना शब्दस्य अर्थपरिवर्तनं जायते, किन्तु काव्ये एतादृशस्य स्वरनामकस्य भेदविशेषस्य उपयोगिता तथा नास्ति प्रायेण यथा वेदेषु। एतद् एव अभिसन्धाय मम्मटेन स्वग्रन्थे प्रोक्तम्। वेदे एव न काव्ये स्वरो विशेष प्रतीति कृत्। मम्मटः स्वरनामकहेतोः इन्द्रशत्रुः इति उदाहरणं ददाति। इन्द्रशत्रुः इत्ययं शब्दप्रयोगः वर्तते कश्चन वैदिकप्रयोगः, यो हि काव्यप्रकाशकारो मम्मटः एतद्द्वारा अर्थभेदं प्रकटयितुं प्रदर्शितवान् अस्ति। किन्तु प्रयोगोऽयं मम्मटेन स्वपरम्परानुसारम् एव महाभाष्यग्रन्थात् स्वीकृतोऽस्ति। महाभाष्ये व्याकरणाध्ययनस्य 14 प्रयोजनानि आख्यापितानि सन्ति। तत्र दुष्टपदप्रयोगरक्षणमपि प्रयोजनत्वेन निरूपितं वर्तते। विषयेऽस्मिन् महाभाष्यकारो ब्रूते दुष्टः शब्दः स्वरतो वर्णतो वा मिथ्या प्रयुक्तः न तमर्थमाह स वाग्यजमानं हिनस्ति यथेन्द्रशत्रुः स्वरतोपराधात्। श्लोकेऽस्मिन् यथेन्द्रशत्रुः इति रूपेण यस्याः घटनायाः सङ्केतः कारितः सा घटना तैत्तरीयसंहितायाः 2 काण्डस्य 5मे प्रपाठके विस्तरेण वर्णिता। घटना इयम् अत्यन्त रुचिकरी स्यात् भवतां विषयावगमनदृष्ट्येति धिया तत्सारांशः उपस्थाप्यते। त्वष्टुः पुत्रः विश्वरूपः आसीत्, यः असुराणां भागिनेयः आसीत्, देवानां च पुरोहितोऽपि। सः प्रत्यक्षरूपेण देवानां कार्यं विदधाति स्म, किन्तु परोक्षरूपेण असुराणामपि कार्यं विदधाति स्म। तमित्थम् आचरन्तं विलोक्य देवराट् इन्द्रः कुपितो बभूव। फलतः तस्य शिरः कर्तितवान्। स्वं पुत्रं मृतं दृष्ट्वा कालान्तरेण त्वष्टा इन्द्रघातकं मृतं पुत्रं मन्त्रमेकं कल्पितवान्, इन्द्रशत्रुर्वर्धस्व। अस्याभिप्रायः इन्द्रघातकपुत्रस्य वृद्धिः भूयात् इति अस्ति। अत्र शत्रुपदं सातयिता अर्थपरकम् आसीत्। इन्द्रशत्रुः पदेऽस्मिन् द्वाभ्यां प्रकाराभ्यां समासः सम्पद्यते। तत्र प्रथमे समासे इन्द्रस्य शत्रुः सातयिता इन्द्रशत्रुः इति रूपं भवति, यस्यार्थः इन्द्रघातकः जायते। अर्थेऽस्मिन् षष्ठी तत्पुरुषसमासः वर्तते। द्वितीये च समासे इन्द्रः शत्रुः सातयिता यस्य स इन्द्रशत्रुः, अर्थात् इन्द्र एव यद्घातकः इत्यर्थः निष्पद्यते। द्वितीये विग्रहेऽस्मिन् बहुव्रीहि समासः वर्तते। एतयोः द्वयोः समासयोः मर्यादया अर्थः भिन्नो भिन्नो द्रष्टुं शक्यते एव। एतयोः त्वष्टुः कृते षष्ठी तत्पुरुषसमासप्रयोगः अभिमतः आसीत्। षष्ठी तत्पुरुषसमासे अन्तोदात्तस्वरविधानं स्वीकृतं वर्तते।
किन्तु मन्त्रपाठावसरे आद्योदात्तात्मकः पाठः समभूत् येन प्रार्थनायाः अर्थः सर्वथा विपर्यस्तः। इत्थम् आद्योदात् अन्तोदात् स्वरभेदेन अर्थभेदः वेदेषु प्रथितः एव। यद्यपि काव्ये शब्दजन्य चमत्कारस्य स्वीकारात् अर्थभेदेपि चमत्कार इति धिया न तथा महत्त्वमस्य केवलम् एकार्थ नियामकावसरे एतदुपयोगित्वात् उल्लेखो विहितो ममटेन। अभिनयः संयोगादि निरूपक कारिकायां कालो नाम स्वरादयः इत्यत्र यत् आदिपदं वर्तते तेन अभिनयादयो गृह्यन्ते। अर्थात् क्वचित् अभिनयेनापि एकार्थता व्यक्ति भवति। यथा एतावन्मात्रस्तनिका एतावन्मात्राभ्याम् अक्षिपत्राभ्याम् एतावन्मात्रावस्था एतावन्मात्रैः दिवसैः। अत्र एतावत् इत्यादि पदाभिव्यक्तेन हस्तचेष्टा विशेषरूपेण आङ्गिकेन अभिनयेन स्तनादीनां कमलकोरकाद्याकारत्व प्रतीतिरिति भावः। अत्र सौन्दर्यातिशयशालिन्या नयनगोचरम् अगतायाः गुणश्रवणमात्रजनितानुरागेण नायकेन अवस्थायां पृष्टायां द्वितीया उक्तिरियम् अथवा चिरप्रवासिनी नायके नायिकावस्थां बोधयन्त्या द्वितीयाः कस्याचित् उक्तिरियं स्यात्। एतस्य श्लोकस्य भवन्तः अन्वयं पश्यन्तु। एतावन्मात्रास्तनिका एतावन्मात्राभ्याम् अक्षिपत्राभ्याम् एतावन्मात्रावस्था एतावन्मात्रैः दिवसैः। एतावन्मात्रस्तनिका एतावन्मात्रौ कमलादिरूपबुद्धिस्थौ स्तनौ यस्यास्तथा भूता एतावन्मात्रस्तनवती इत्यर्थः। अत्र एतावन्मात्रपदस्य अभिनयेन आकारयत्ता बोध निर्दिश्यते कयाचित् इति भावः। एतावन्मात्राभ्याम् इति पदम् अनुपदमेव वक्ष्यमाण अक्षिपत्राभ्याम् इत्यस्य विशेषणं वर्तते। एवं विवक्षित कमलादिरूपं परिमाणं यथोक्ते एतावन्मात्रे ताभ्याम् एतावन्मात्राभ्याम् इत्यर्थः। अक्षिपत्राभ्यां नयनदलाभ्याम् उपलक्षिता इत्यर्थः। इत्थं भूतलक्षणे इत्यनेन पाणिनिसूत्रेण तृतीया विभक्ति अत्र। एतावन्मात्रावस्था एतत् विवक्षितं परिमाणम् उच्यतादि यस्या सा एतावन्मात्रा तथा भूता अवस्था स्वरूपं यस्या सा एतावन्मात्रैः दिवसैः एतद् बुद्धिस्थं परिमाणं संख्या येषां तथाविधैः दिवसैः लक्षणया वर्षैः उपलक्षिता परिच्छिन्नेति भावः। वर्षकथनस्य एव प्रायसो लोकव्यवहारसिद्धत्वात् दिवसैः करणे वा तृतीया वर्तते। अत्र बुद्धिस्थ तत्तद् अर्थशक्यतया नानार्थानाम् एतच्छब्दानां वाचकत्वम् अभिनयेन स्तनादिगत परिणाम विशेषरूपे अर्थे नियम्यते। अभिनयोऽत्र स्तनप्रदर्शने आमलक मुकुलाद्याकारः, अवस्था प्रदर्शने उच्चता पुष्टतादि प्रदर्शकः, दिवस प्रदर्शने अंगुल्यादि धारणादिः। अत्र हस्तादिक्रियया नायिकावस्थानुकरणम् अभिनयः। यदवा आकार प्रदर्शिका हस्तादिक्रियया नायिकादि अवस्थानुकरणम् अभिनयः, यदवा आकार प्रदर्शिका हस्तादिचेष्टा अभिनयः। इत्थम् आचार्य मम्मटः अभिधानियामकान् संयोगादि हेतून् विवेचितवान्। प्रस्तुतेऽस्मिन् पाठ्ये स्वरः हेतुः अभिनय हेतुश्च निरूपणाय अवशिष्टौ आस्ताम्। अतः इमौ क्रमशोऽत्र निरूपितौ। इदानीं मम्मटो ब्रूते इत्थं संयोगादिभिः एकार्थे अभिधानियामक हेतुभिः अर्थान्तराभिधायकत्वं निवार्यते। तथापि अर्थान्तराभिधायकत्वे निवारितेपि यत् अर्थान्तर प्रतिपादनं जायते तत्र अभिधा व्यापारः न भवितुम् अर्हति। यतः अभिधा एकस्मिन्नेव अर्थे तु नियमिता एव, अतस्तत्राभिधा न स्यात्। लक्षणापि भवितुं नार्हति, यतः लक्षणा हेतुषु मुख्यार्थबाधादिषु एकोऽपि हेतुर्न तिष्ठति, अतस्तत्र लक्षणापि न स्यात्। अतस्तत्र अंजनं व्यंजनं व्यापार एव नान्यः इत्यर्थः। आर्थी मूल व्यंजनोदाहरणं साम्प्रतं भवतां पुरस्तात् उपस्थाप्यते। इतः पूर्वं भवन्तः नानार्थकानां शब्दानाम् एकस्मिन् अर्थे अभिधा कथं नियन्त्रिता भवति इत्यदर्थं संयोगादीन् हेतून् पठितवन्तः। इदानीं भवन्तः
प्रकरणादि हेतुना अभिधात्वे एकस्मिन् अर्थे नियन्त्रितेपि यत् अर्थान्तर प्रतिपादनं तत् कथमिति रहस्यं पठिष्यन्ति। मम्मटः साम्प्रतम् एव एतद् निरूपयति। यथा भद्रात्मनो दुरधिरोहतनोर्विशाल वंशोन्नतेः कृतशिली मुख संग्रहस्य यस्यानुपप्लुतगतेः परवारणस्य दानाम्बुसेकसुभगः सततं करोभूत्। कस्यचित् राज्ञो वर्णनमिदम् अस्मिन् श्लोके यावन्तः अनेकार्थकाः शब्दाः तेषां प्रकरणादिना हेतुना एकस्मिन् अर्थे नियन्त्रणं जायते। तथापि राजपरकात् अर्थात् भिन्नतया कश्चिद् गजपरकः अर्थः निर्गच्छति। अयं यः अपरार्थो व्यज्यते सः व्यञ्जनावृत्त्या आगच्छति। अत्र हि अपरार्थः शब्दमाहात्म्यात् अपरार्थः प्रतीतिः। अतः अभिधामूला शाब्दी व्यञ्जना अत्र। इदानीं भवतां पुरस्तात् पृथक् पृथक् अर्थः उपस्थाप्यते येन भवन्तः अभिधामूलां शाब्दी व्यञ्जनां ज्ञातुं सक्षमाः भवेयुः। पद्यस्मिन् यस्य अर्थात् यत् शब्दः यः वर्तते सः प्राकरणिक राजपरः। इत्थं करणे यस्य प्रकृतस्य राज्ञः करः पाणिः सततं निरन्तरं दानस्य वितरणस्य सम्बन्धी यदम्बु जलं तस्य सेकेन सेचनेन सुभगः शोभनोऽभूत्। पुनश्च कीदृशस्य यस्य भद्रशोभनः आत्मा स्वरूपम् अंतःकरणं वा यस्य तथा भूतस्य। तथा दुरधिरोहा परैः अनभिभवनीया तनुः शरीरं यस्य तथा भूतस्य। तथा विशाले महति वंशे कुले उन्नति आधिक्यं महत्त्वं वा ख्यातिर्वा यस्य तथा विधस्य। विशालस्य वंशोन्नतिः यस्मात् इति। तथा कृतः शिलीमुखानां बाणानां संग्रहो अभ्यास दाढर्यार्थं येन तस्य। तथा अनुपप्लुता अबाधिता गति ज्ञानं यस्य तादृशस्य अनुपप्लुतानाम् अदुष्टानां गति हितकर्ता यस्य तस्य वा। तथा परान् शत्रून् वारयति इति परवारणः तस्य शत्रुनिवारकस्य इति भावः। इदानीं भवतां सुविधानुसारं पद्यस्य अस्य यः उपर्युक्तः राजपरको अर्थः वर्तते तस्य भावार्थः इतोपि स्पष्टरूपेण उपस्थापयितुं प्रयत्यते। यः सुन्दरं रूपं धारयति यो हि विशालवंशे लब्धजनिः वर्तते, यो हि स्वपार्श्वे अनेकेषां बाणानां संग्रहं करोति, यो हि शत्रून् निवारयति तस्य राज्ञः करः दानाम्बुसेकेन सुभगः अभूत्। अयमेव पद्यस्य अस्य सामान्योऽर्थो वर्तते यो हि प्रस्तुतार्थः प्रकरणादि हेतुना। अत्र संयोगादि हेत्वनन्तरं कथं नाभिधा नियामकम् इति प्रश्ने राज्ञः सम्मुखोपस्थित्वात् तस्यैव प्राकरणिकत्वं सम्पद्यते। नान्यस्य हेतोः अवकाशः अत्र। किन्तु अत्र नानार्थक शब्दमहीना यः अपरार्थः गजपरकः अर्थान्तरं वा स्फुटति सोऽपि अपरार्थः उपस्थाप्यते भवतां समेषां पुरस्तात्। यस्य परस्य उत्कृष्टस्य वारणस्य गजस्य करः सुण्डादण्डः सत्तं निरन्तरं दानाम्बुसेकसुभगः मदजलसेकसुन्दरः अभूत् इत्यन्वयः। कीदृशस्य यस्य भद्रात्मनः भद्रजातीयस्य भद्रो मंदो मृगश्चे इत्यादिका एता अष्ट योनयः वर्तन्ते तावत्। दुरधिरोह तनोः अत्युच्चत्वात् दुःखादिरोह शरीरस्य विशाल वंशवत् दीर्घवेणुवत् उन्नति उच्चता यदवा विशाला वंशस्य पृष्ठदण्डस्य उन्नतिः यस्य वंशे संगेन वये वेणौ पृष्ठाद्यवयोऽपि च इति कोशः। कृत शिलीमुख संग्रहस्य कृत भ्रमर संग्रहस्य अनुपप्लुप्तगतेः अनुद्धत गमनस्य इत्यर्थः। गजपरकोऽयम् अपरार्थः भवतां सौकर्याय भावार्थरूपेण उपस्थाप्यते। इदानीं यो हि गजः भद्रजातीयः यो हि दुरधिरोह तनुः वर्तते अर्थात् यस्य शरीरे कोऽपि आरोहणं कर्तुं दुःखेनैव क्षमते न च सुखेन सः दुरधिरोह तनुः वर्तते। यो हि भ्रमर संग्रहं कृतवान् अस्ति यो हि सम्यक् रूपेण गमनं करोति तस्य परवारणस्य गजस्य करः सुण्डादण्डः दानाम्बुसेकसुभगः मदजलसेकेन सुभगः सुन्दरः अभूत् इति भावः। अत्र राजा वाच्यो हस्ति प्रतीयमानः। अत्र अनेकार्थकानां भद्रात्मनः इत्यादि शब्दानाम् अभिधायाः राज्ञी
तदन्वय योग्ये चार्थे प्रकरणेन नियन्त्रणेऽपि सहृदयानां वासनावशात् प्रतिभा सामर्थ्यात् या गजस्य तदन्वय योग्यस्य चार्थस्य प्रतीतिः सा व्यञ्जनया एव एति भावः। द्वितीयार्थस्य तात्पर्य विशेषस्यापि तात्पर्यग्राहक प्रकरणादि अभावात् व्यंग्यबोध विषयत्वम् एवेति बोध्यम्। अत्रोक्त विशेषण विशिष्ट हस्ति प्रतीतौ नृपगजयोः द्वयोः अपि अर्थयोः मिथः संबन्धे उपमानोपमेय भावोऽपि व्यंग्यः एव। उपमानोपमेय भावोऽत्र मिथो असंबन्धार्थ बोधन जन्य चमत्कारानुभूतये एव। प्रस्तुते पद्ये या द्वितीयार्थ प्रतीतिः गजरूपा वर्तते तस्याम् अभिधायाः न अवसरः, यतो हि अभिधा राजरूपम् अर्थं बोधयित्वा विरत व्यापारा जायते। किंचात्र लक्षणापि न प्रसज्येत, यतो हि द्वितीयार्थ प्रतीति अवसरे मुख्यार्थ बाधादि हेतुः अपेक्षते। मुख्यार्थ बाधादि हेतोः तत्वादेव लक्षणा प्रसज्यते। अतः अस्यां द्वितीयार्थ प्रतीतौ लक्षणापि न स्यात्। तथापि द्वितीयार्थ प्रतीतिः जायते तदा तत्र व्यञ्जना व्यापारः एव। इत्थं काव्यप्रकाशस्य द्वितीयोल्लासस्य अध्ययनेन विस्तृतरूपेण शब्दप्रकाराः भवद्भिः पठिताः। वृत्तिं विना शब्दात् अर्थावबोधो न भवितुमर्हति। वृत्तिर्नाम शब्दस्य व्यापारः, सा च वृत्तिस्त्रिविधा अभिधा लक्षणा व्यञ्जना चेति। तत्र संकेतितार्थ बोधजनको व्यापारो अभिधा सैव शक्ति अपि उच्यते। इत्थं प्राक् प्रतिपादितमेव। मुख्यार्थ बाधादि सहकार्यापेक्षया मुख्यार्थ संबद्धार्थ बोधजनकः आरोपितः शब्द व्यापारो लक्षणा, सा च शक्यतावच्छेदक आरोपरूपा। यथा गंगायां घोषः इत्यत्र तीरवृत्ति घोषाधारत्वस्य प्रवाहो आरोपः, तथा च सिंहो माणवकः इत्यत्र सिंहपद शक्यतावच्छेदक सिंहत्वस्य माणवके आरोपः। व्यञ्जना च शक्तिलक्षणादि अजन्य प्रतीतिजनकः पदादिगतो व्यापारः, स च ध्वनन द्योतन अंजन व्यञ्जना अवगमन प्रत्यायन प्रकाशनादि पद व्यपदेश्यः। शाब्दी व्यञ्जना द्विविधा अभिधा मूला व्यञ्जना लक्षणा मूला व्यञ्जना चेति अभिधावत् लक्षणापि शब्दस्य व्यापारः इति शब्दाश्रिता। ततश्च तन्मूलो व्यञ्जनापि शब्दाश्रितैव भवितुं युक्ता। इदमेव लक्षणामूल व्यञ्जनायाः व्यञ्जत्वे बीजम् इति वदन्ति आचार्याः। तत्राभिधामूला व्यञ्जना भद्रात्मनः इत्यादि पद्येन स्पष्टतां गता। लक्षणामूला व्यञ्जना तु गंगायां घोषः इत्यादि उदाहरणैः भवद्भिः पठिता। शाब्दी व्यञ्जना नाम शब्दस्य पर्याय परिवृत्ति असहत्वाच्च शब्दमूलत्वेन व्यपदेश, अर्थात् यत्र शब्दस्य परिवर्तनात् तादृशः चमत्कारः नश्यति शाब्दी व्यञ्जनायां शब्दः स्व परिवर्तनं न क्षमते, नो चेत् तस्य द्वितीयार्थस्य उद्गमः एव न स्यात्। व्यञ्जक शब्द विवेचनम् इदानीं क्रियते। एतावता मम्मटेन द्वौ शब्दौ वाचक लाक्षणिकौ प्रपञ्चितौ भवद्भिश्च पठितौ। इदानीं तृतीयः शब्द प्रकारः व्यञ्जनाख्यः प्रपञ्चते। यतो हि पूर्वमेव उक्तमासीत् यत् शब्दः त्रिविधः, वाचकः लाक्षणिकः व्यञ्जकश्च। इत्थं वाचकस्य शब्दस्य तावत् निरूपणं पूर्वमेव अभवत्, भवन्तः पठितवन्तः। तावत् लाक्षणिकः यः शब्दः वर्तते तस्य वर्णनं लक्षणामुखेन अभवत्, तद्भुर्लाक्षणिकः इति तावत् कथनेन मम्मटः तावत् द्वितीयस्य लाक्षणिकस्य शब्दस्य प्रतिपादनं कृतवान्। पुनश्च इदानीं तृतीयः शब्दः तावत् निरूपयितुम् अवशिष्टः वर्तते, तस्य तृतीयशब्दस्य विवेचनं साम्प्रतं जायते। तद्युक्तो व्यञ्जकः शब्दः, अर्थात् व्यङ्ग्यार्थपरः शब्दः व्यञ्जकः भवति। पुनश्च इदानीं मम्मटः शाब्दी व्यञ्जनायां शब्दस्य प्राधान्यम् अर्थस्य च गौरतां प्रतिपादयति। यत्सोऽर्थान्तरयुक्त तथा अर्थोऽपि व्यञ्जकस्तत्र सहकारितया मतः, यत् यस्मात् कारणात् सः शब्दः अर्थान्तरयुक्त अर्थस्य स्वशक्ति प्रकृतार्थस्य अनन्तरं व्यवधानं तेन युक्तः सन् तथा व्यञ्जको भवति। अतः तत्र काव्ये अर्थोऽपि स्वशक्य प्रकृतार्थेऽपि सहकारितया विशेषणी भावेन अपराधानतया इति भावः व्यञ्जको मतः सम्मतः इत्यर्थः। स्वशक्य प्रकृतार्थबोधनान्तरमेव व्यङ्ग्यार्थबोधनात् अर्थस्य सहकारित्वम् इति भावः। अर्थात् शाब्दी व्यञ्जनायां शब्दस्य प्राधान्यं भवति, अर्थस्य च गौणता भवति। अयं हि व्यवहारः मल्लग्रामः इति नयेन प्रचलति। यथा कस्मिंश्चित् ग्रामे मल्लाः अधिकाः वसन्ति
तत्र अन्यजातीयाः अपि पुरुषाः वसन्ति किन्तु तत्र प्राधान्यात् मल्लग्रामोऽयमिति व्यवहारः जायते। तथैव शाब्दिकव्यञ्जनायामपि शब्दस्य प्राधान्यकारणात् स्थितस्यापि अर्थस्य तद्गौणत्वात् शाब्दिकव्यञ्जनाव्यवहारः प्रवर्तते इति भावः। इदानीं भवतां समेषां पुरस्तात् विषयसङ्ग्रहः क्रियते। इतः पूर्ववर्तिनि पाठे भवन्तः एकार्थनियामकेषु हेतेषु संयोगात् आरभ्य व्यक्तिपर्यन्तं हेतून् पठितवन्तः आसन्। ततः परं द्वौ हेतु वर्णनीयौ आस्ताम्। अयोः हेतोः ज्ञानं भवन्तः प्रस्तुत पाठमाध्यमेन कृतवन्तः। पूर्वम् अस्य पाठस्य प्रारम्भः आसीत् तावत् स्वर हेतुवर्णनेन। इन्द्रशत्रुः इत्यत्र स्वरनामकस्य हेतोः उदाहरणमासीत्। तच्च उदाहरणं भवन्तः पठितवन्तः यत् स्वरपरिवर्तनेन अर्थपरिवर्तनं कथं जायते तद् भवन्तः ज्ञातवन्तः। तदनन्तरं भवन्तः संयोगो विप्रयोगश्च साहचर्यं विरोधिता अर्थः प्रकरणं लिंगं शब्दस्यान्यस्य सन्निधि सामर्थ्यम् औचिति देशः कालो व्यक्तिः स्वरादयः शब्दार्थस्यानवच्छेदे विशेषस्मृतिहेतवः इति पूर्व प्रतिपादितायाम् अस्यां कारिकायां कालो व्यक्तिः स्वरादयः इत्यत्र यत् आदिपदं वर्तते तदादिपदेन अभिनयः परिगृह्यते। अभिनयस्य कथम् उदाहरणं भवितुमर्हति इति भवन्तः ममटानुसारं ज्ञातवन्तः। ममटः अभिनयस्य उदाहरणं प्रस्तौति। एतावन्मात्रस्तनिका एतावन्मात्राभ्याम् अक्षिपत्राभ्याम् एतावन्मात्रावस्था एतावन्मात्रैः दिवसैः इति हस्तादिचालनपूर्वकम् अभिनयेन इयत्ताबोधः कार्यते। तदनन्तरं भवन्तः आर्थिव्यञ्जनायाः उदाहरणं पठितवन्तः। भद्रात्मनो दुरधिरोह तनोर्विशाल वंशोन्नतेः कृतशिलीमुखसङ्ग्रहस्य यस्यानुपप्लुतगतेः परवारणस्य दानाम्बुसेकसुभगः सततं करोभूत् इत्यत्र प्रस्तुतार्थः कश्चित् अन्यः वर्तते, अपरार्थः कश्चित् अन्यः वर्तते। प्रस्तुतार्थः यः वर्तते तस्य अर्थस्य एकार्थ नियमनं संयोगादि हेतुभिः जायते। तत्र प्रकरणोपः हेतु वर्तते तेन एकस्मिन् अर्थे मुख्यार्थे वा अभिधायाः नियमनं कृते तत्पश्चादपि कश्चन अपरः अर्थः निष्पद्यते। स च अर्थः यः निष्पद्यते सः व्यञ्जनावृत्त्या एव निष्पद्यते। तत्र अभिधा भवितुं नार्हति यतोहि अभिधायाः एकस्मिन् अर्थे नियन्त्रणं पूर्वतः एव जातं वर्तते। लक्षणायाः अपि कृते अवसरः नास्ति यतोहि लक्षणोत्थाने हेतुत्रयस्य आवश्यकता भवति। तच्च हेतुः वर्तते मुख्यार्थस्य बाधः, मुख्यार्थेन सह सम्बन्धः, रूढि प्रयोजनान्यतरम् अत्र एकोपि हेतुः नास्ति। एतस्मात् कारणात् लक्षणायाः कृते अपि अत्र द्वितीयार्थ उपस्थापने अवसरः नास्ति। अत्र द्वितीयार्थः यः उपस्थितो भवति तत्र व्यञ्जनायाः एव महत्त्वं नन्यस्य कस्यचिदपि। तदनन्तरं व्यञ्जकः शब्दः कथं भवति तद्युक्तः व्यञ्जको शब्दः इति रूपेण भवन्तः पठितवन्तः। एवं वर्णनेन प्रस्तुत पाठोऽयम् अत्रैव समाप्तिमेति। धन्यवादः।